श्रीगुरुभ्यो नमः। उभयगतिरिह भवति इति परिभाषायाः तत्र कश्चन भागः पाठितः। इदानीं कियत्पर्यन्तं पाठितम् इत्युक्ते कर्तरिकर्मव्यतिहारे इत्यादिषु लोकप्रसिद्धक्रियायाः ग्रहणं भवति। विप्रतिषिद्धं चानधिकरण इत्यत्र अनधिकरणशब्देन लोकप्रसिद्धद्रव्यं ग्राह्यम् इति तावत्पर्यन्तं पाठितं। परन्तु तत्र कः संशयः भवति, परिभाषा कथम् अस्ति, उभयगतिरिह भवति इति अस्ति, तर्हि सर्वत्र उभयोः अपि अर्थयोः ग्रहणं भवतु नाम तर्हि किं भवति, कर्तरिकर्मव्यतिहारे इत्यत्र कर्मशब्देन लोकप्रसिद्धक्रियायाः अपि ग्रहणं भवति। शास्त्रप्रसिद्ध कर्तुरीप्सिततमं कर्म इति ईप्सिततमस्यापि ग्रहणं भवति, तद् भवतु नाम उभयोः अपि ज्ञानं भवतु। कर्मवेगेभ्यः करणे इत्यत्रापि साधकतमस्यापि ग्रहणं भवति, तद्वत् लोकप्रसिद्धक्रियायाः अपि ग्रहणं भवतु नाम विप्रतिषिद्धम् इत्यत्र अधिकरणशब्देन आधारस्यापि ग्रहणं भवतु, द्रव्यस्यापि ग्रहणं भवतु इति संशयः भवेत्। परन्तु अस्माभिः कः अर्थः निर्णीतः इत्युक्ते लोकप्रसिद्धः एव अर्थः ग्राह्यः तत्र तेषु सूत्रेषु। कर्मव्यतिहारे इत्यत्रापि भवतु, कर्मवेगेभ्यः करणे इत्यत्रापि भवतु, विप्रतिषिद्धम् इत्यत्रापि वा भवतु, सर्वत्र लोकप्रसिद्धः अर्थः ग्राह्यः इति। परन्तु कर्मणि द्वितीया इत्यत्र कर्मशब्देन किं गृह्यते, शास्त्रप्रसिद्धं कर्म एव गृह्यते। कर्तृकर्णयोः तृतीया इत्यत्र कर्मशब्देन शास्त्रप्रसिद्धमेव कर्मं गृह्यते। सप्तम्यधिकरणे च इत्यत्र अधिकरणशब्देन शास्त्रप्रसिद्धमेव अधिकरणं गृह्यते। तर्हि उभयगतिरिह भवति इति यद्यपि परिभाषा अस्ति, तथापि कुत्रचित् कृत्रिमस्य एव, कुत्रचित् अकृत्रिमस्य एव। इत्युक्ते इतः पूर्वं तावत् कर्तरिकर्म इत्यादिषु लोकप्रसिद्ध अकृत्रिमस्य अर्थस्य एव ग्रहणं, कर्मणद्वितीया इत्यादिषु तावत् शास्त्रप्रसिद्ध कृत्रिमस्य एव अर्थस्य ग्रहणं। संख्यायाः अतिशदन्तायाः इत्यत्र उभयोः अपि उभयविधकृत्रिमाकृत्रिमसंख्ययोः अपि ग्रहणं। कथं वा एवं भवति इति संशयः। तद्वदति तत्र क्व उभयगतिः, कस्मिन् सूत्रे उभयोः अपि अर्थयोः ज्ञानं भवति, ग्रहणं भवति, क्व अकृत्रिमस्य, कुत्र लोकप्रसिद्धस्य, क्व कृत्रिमस्य इत्येतत् सर्वं कथं ज्ञेयमित्युक्ते व्याख्यानमेव शरणम्। अस्मिन् विषये व्याख्यानमेव प्रमाणं भवति। नो व्याख्यानं कस्य आधारेण व्याख्यानं भवति इति पृष्टे लक्ष्यानुसारि व्याख्यानं। व्याख्यानं कथं भवति, स्वेच्छया व्याख्यानं न भवति। तत्र लक्ष्यं दृष्ट्वा लक्षणं, लक्ष्यलक्षणे व्याकरणम् इति वदन्ति किल, तर्हि लक्ष्यानुरोधेन एव लक्षणम्। एवञ्च व्याख्यातारः किं कुर्वन्ति एतादृशसन्दर्भे, लक्ष्यं पश्यन्ति। कर्मणि द्वितीया इत्यत्र कर्मशब्देन यदि लोकप्रसिद्धकर्म गृह्यते, क्रिया गृह्यते, समीचीनं न भवति। शास्त्रप्रसिद्धं यदि ईप्सिततमं गृह्यते तर्हि तत् समीचीनं, तर्हि तत्र शास्त्रप्रसिद्धं कृत्रिममेव ग्राह्यं। कर्तरिकर्मव्यतिहारे इत्यत्र क्रियाविनिमयः एव अर्थः इष्टः, ईप्सिततमविनिमयः इति अर्थः न भवति तत्र। यदि तथा गृह्यते लक्ष्यं न सिद्ध्यति। एवञ्च लक्ष्यानुसारि व्याख्यानमेव अस्माकम् एतादृशसन्दर्भे प्रमाणं भवति, शरणं भवति। अत एव आम्रेडितशब्देन कृत्रिमस्यैव ग्रहणं, न तु द्विः त्रिः घुष्टमात्रस्य। आम्रेडितम् इति विद्यते, द्विवारम् अथवा त्रिवारं यः कश्चन विषयः, यः कश्चन शब्दः उच्चैः उच्यते, तेषां शब्दानां मिलित्वा आम्रेडितम् इति नाम। द्विः वा भवतु त्रिः वा भवतु, लोके आम्रेडितम् इति पौनःपुण्यम् इति वदन्ति किल, पुनः पुनः घोषणं करोति इति, तस्मिन् अर्थे आम्रेडितशब्दः विद्यते। शास्त्रे आम्रेडितम् इति अन्यत् किञ्चित्, किम् इत्युक्ते तस्य परमाम्रेडितम् इति एकं सूत्रं। सर्वस्य द्वे इति यदा तावत् सर्वस्यापि पदस्य द्वित्वं भवति, तदानीम् तद्वयोः मध्ये उत्तरत्र परत्र यत् विद्यते तस्य शब्दस्य आम्रेडितम् इति नाम। तस्य परमाम्रेडितम् इति विद्यते।
एवञ्च तस्मिन् प्रकरणे येन येन सूत्रेण द्वित्वं विहितं तादृश द्वित्वस्थले परत्र विद्यमानस्य आम्रेडितम् इति संज्ञा, एतत् कृत्रिमा संज्ञा। लोके तावत् न केवलं द्विवारं त्रिवारं वा उच्चरितं भवतु, बहुवारं वा उच्चरितं भवतु, मिलित्वा सर्वस्यापि आम्रेडितम् इति न व्यवहारः विद्यते। तर्हि किम् आम्रेडितशब्देन, आम्रेडितशब्दः विद्यते, आम्रेडितस्य इति विद्यते। तस्य आम्रेडितशब्देन लोकप्रसिद्धम् आम्रेडितं ग्राह्यम् अथवा शास्त्रप्रसिद्धम् इति प्रश्ने कृत्रिममेव आम्रेडितं ग्राह्यम् इति के वदन्ति? व्याख्यातारः वदन्ति। अत एव आम्रेडितशब्देन कृत्रिमस्यैव ग्रहणम् इत्युक्ते एवं व्यवस्था। यद्यपि उभयोः अपि ज्ञानम्, उभयोः ग्रहणं, तथापि कुत्रचित् कृत्रिमस्य, कुत्रचित् अकृत्रिमस्य, कुत्रचित् उभयोः इति नियमः नियमस्य विद्यमानत्वादेव एवं व्यवहारः अस्ति। आम्रेडितशब्देन कृत्रिमस्यैव ग्रहणं, न तु द्विस्त्रिः घुष्टमात्रस्य। कुत्र अस्ति एतत् सर्वं? स्पष्टं चेदं संख्यासंज्ञासूत्रे भाष्ये। यतः नागेशः अपि स्वयं न किमपि वदेत्, कस्यापि प्राचीनग्रन्थस्य प्रामाणिकस्य आधारेणैव वदेत्। किं प्रमाणम् इत्युक्ते, संख्यासंज्ञासूत्रे बहुगणवतुडति संख्या इति सूत्रमेव संख्यासंज्ञासूत्रं, तत्र भाष्यकारः वदति। समाप्तम्। अन्यः विषयः, यत्तु संज्ञाशास्त्राणां मच्छास्त्रे अनेन शब्देन एते एव नियमार्थत्वं कृत्रिमाकृत्रिमन्यायबीजम् इति तन्न तेषाम् अगृहीतशक्तिग्राहकत्वेन विधित्वे सम्भवति नियमत्व अयोगात्। अयं तावत् अन्यः विचारः। परिभाषायाः अवतारः समाप्तः, अर्थः उक्तः, फलं किमिति उक्तं, सर्वं साधितम्। अन्यः विषयः, ननु कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति अवतारिकायां कश्चन विषयः उक्तः किल, सः तावत् निर्मूलः इति त्वया न चिन्तनीयं। सोऽपि वादः तत्र बलीयान् अस्ति सः वादः इति केचन वदन्ति। किं वदन्ति इत्युक्ते, इदानीं किमुक्तं तत्र, यदा तावत् एकः संज्ञाशब्दः प्रयुज्यते तदानीं लोकप्रसिद्धसंज्ञाशब्दत्वेन सः ग्राह्यः उत शास्त्रप्रसिद्धसंज्ञाशब्दत्वेन सः ग्राह्यः इति प्रश्नः। तदानीमेव अवतारिकायां कृत्रिमाकृत्रिमयोः इति परिभाषा न्यायः आदृतः। कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः। किमर्थं सः न्यायः कृतः? न्यायः नाम न्यायस्यापि किञ्चित् मूलं स्यात् किल। न्यायः इत्युक्ते एकं वाक्यं विद्यते इति कारणात् अङ्गीकर्तव्यं वा? तथा न, तस्यापि बीजं किमपि अस्ति वा इति पृष्टे तस्यापि न्यायस्य बीजं कारणं किञ्चिदस्ति। किं कारणम् इति वदति, पश्यतु, संज्ञासूत्राणि सन्ति किल, तानि संज्ञासूत्राणि नियमसूत्राणि एव। वयं तावत् संज्ञासूत्राणि इति वदामः, परन्तु तानि नियमसूत्राणि। नियमः नाम व्याकरणशास्त्रे नियमशब्दः, नियमसूत्रम् इत्यादिषु नियमशब्दः कस्मिन् अर्थे प्रयुज्यते इत्युक्ते, इतरनिवृत्त्यर्थम्, इतरनिवारकः यः अस्ति सः नियमः इत्युच्यते। पश्यतु, वृद्धिरादैच् इति संज्ञासूत्रं। पाणिनिः किं करोति? आ ऐ औ इति एतेषां त्रयाणां वृद्धिः इति संज्ञा इति संज्ञासूत्रम्। आकार ऐकार औकाराः वृद्धिः इत्युक्ते एतेषां त्रयाणां वृद्धिः इति नाम इति वयं जानीमः। तादृशव्यवहारं दृष्ट्वा श्रुत्वा वयं जानीमः। सः व्यवहारः किमर्थः? किमर्थं पाणिनिः आ ऐ औ इति एतान् त्रीन् उद्दिश्य वृद्धिः इति किमर्थं सः वदति? व्यर्थं वदति वा? न, व्यर्थं न। किमर्थं वदति इत्युक्ते, मम शास्त्रे आ वृद्धिः इत्युक्ते आ ऐ औ इति एते त्रयः एव ग्राह्याः। वृद्धिशब्देन लोकप्रसिद्धवृद्धिः, आशौचप्रकरणे वृद्धिः इति अस्ति किल, सः अर्थः न ग्राह्यः। वृद्धिः इति गणनसमये कुर्वन्ति किल, तदपि न कर्तव्यं, तदपि न ग्राह्यं।
मम शास्त्रे वृद्धिः इत्युक्ते आ ऐ औ इति एते ग्राह्याः इत्युक्ते एते एव ग्राह्याः, अन्ये न ग्राह्याः। एवञ्च वृद्धिरादैच् अदेङ्गुणः इत्यादि संज्ञासूत्राणि किमर्थानि इत्युक्ते नियमार्थानि। नियमः नाम इतरनिवृत्तिः। तर्हि कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इत्युक्ते अकृत्रिमे कार्यसम्प्रत्ययः न भवति। तर्हि संज्ञासूत्राणि वस्तुतः नियमसूत्राणि, अतः तदेव कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति परिभाषायाः अङ्गीकारे बीजभूतं विद्यते इति वदति। संज्ञाशास्त्राणां मच्छास्त्रे अनेन शब्देन एते एव इति नियमार्थत्वं। संज्ञाशास्त्राणि किमर्थानि सन्ति इत्युक्ते मच्छास्त्रे अनेन शब्देन एते एव ग्राह्याः इति नियमार्थं सन्ति संज्ञाशास्त्राणि। नियमः एव संज्ञाशास्त्राणां प्रयोजनम् इति वदति। नियमसूत्रम् इति अन्यद् विद्यते। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च इति षड्विधसूत्राणि सन्ति। तत्र संज्ञासूत्राणि अपि नियमसूत्राण्येव। एवञ्च नियमः अन्यनिवारणम् इति कारणात् कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति तस्याः परिभाषायाः तस्य न्यायस्य इदमेव बीजम् इति वदति। संज्ञाशास्त्राणां मच्छास्त्रे पाणिनिशास्त्रे अनेन शब्देन एते एव इति नियमार्थत्वमेव कस्य बीजं, कस्य कारणं कृत्रिमाकृत्रिमन्यायबीजम् इति यत् उच्यते तत् न, तत्तावत् असमीचीनम्। अविचार्य तथा उक्तम्। तेषाम् अगृहीतशक्तिग्राहकत्वेन विधित्वे सम्भवति नियमत्व अयोगात्। पश्यतु, नियमस्य स्वरूपं किम् इत्युक्ते व्याकरणशास्त्ररीत्या सिद्धे सत्यारम्भः नियमाय भवति। एकः विषयः सिद्धः स्यात्। सिद्धः नाम पूर्वमेव सर्वैः अपि ज्ञातः स्यात्। एवञ्च यदा एकः विषयः पूर्वं ज्ञातः पुनरपि आचार्यः ज्ञातमेव विषयं यदि पुनः वदेत् तर्हि किमर्थम् आचार्यः ज्ञातमेव विषयं पुनः वदति इति संशयः। यतः पुनः वदति तेन सह ज्ञापयति एतद् भिन्न अर्थाः त्वया न ग्राह्याः। सिद्धे सति ज्ञाते सति आरम्भः सूत्रादिकरणं नियमाय भवति, इतरेषाम् अर्थानां तावत् निवृत्त्यै भवति इत्युक्ते। पश्यन्तु, इदानीं सर्वे बहवः सन्ति, 10 छात्राः सन्ति। 10 अपि छात्राः इदानीम् आगच्छन्तः सन्ति। तदानीम् अहं तेषां मध्ये एकं निर्दिश्य त्वम् अत्र आगच्छ इति अहं वदामि। तदानीं मम वाक्यस्य किं तात्पर्यम् इत्युक्ते, पश्यन्तु, सर्वेपि आगच्छन्ति। यदि सर्वे आगच्छन्ति तर्हि तत्र अन्यतमः एकः अपि अवश्यम् आगच्छेत्। परन्तु अहं झटिति किं वदामि, त्वम् आगच्छ इति अहं वदामि। तर्हि तेषां 10 मध्ये एकः किं चिन्तयति, आचार्यः इतरेषां सर्वेषामपि आगमनं न वाञ्छति, ममैव आगमनं सः वाञ्छति इति सः प्रथमम् आगच्छति। इतरे 9 छात्राः किं चिन्तयेयुः, वयं सर्वेपि आगच्छन्तः एव स्म। तदानीम् आचार्यः आगच्छ इति अन्यं दृष्ट्वा यतः उक्तवान्, ततः अस्माभिः न आगन्तव्यम् इति ते तत्रैव तिष्ठेयुः। अतः सिद्धे सत्यारम्भः नियमाय भवति, इतरेषां निवृत्त्यै भवति। एतदेव नियमस्य स्वरूपम्। तर्हि बहु अस्ति। इदानीं पश्यन्तु, त्वया किमुक्तं, वृद्धिरादैच् इति सूत्रं यद्यपि संज्ञासूत्रं तथापि नियमसूत्रमेव अङ्गीकर्तव्यम् इति उक्तं किल। नियमः कदा भवति, सिद्धे सत्येव। सिद्धः नाम कः इत्युक्ते आकार ऐकार औकाराणां पूर्वमेव यदि वृद्धिः इति संज्ञा सिद्धा, एतेषां वृद्धिः इति संज्ञा अस्ति इति यदि सर्वेपि छात्राः वैयाकरणाः जानीयुः, तदानीं वृद्धिरादैच् इति यदि सूत्रम् आचार्यः कुर्यात् तदानीं कः संशयः भवति, किमर्थम् आकार ऐकार औकाराणां वृद्धिः इति संज्ञा लोकप्रसिद्धा किल, पुनः आचार्यः किमर्थं वदति इत्युक्ते एतद् भिन्नानां
केषाम् इत्युक्ते आशौचप्रकरणसिद्धानाम् अथवा गणितप्रकरणसिद्धानाम् अर्थानां ग्रहणं न कुर्यात् इति तेषां निवृत्तये एव वृद्धिरादेच् इत्यादि संज्ञासूत्राणि करोति इति निश्चेतुं शक्नुमः वयं। परन्तु तथा नास्ति। किमस्ति इत्युक्ते आकार इकार उकाराणां वृद्धि इति संज्ञा एव नास्ति, कोऽपि न जानाति। इदानीं 10 आगच्छन्ति अथवा 10 छात्राः नैव आगच्छन्ति इति स्वीकरोतु। तत्र 10 छात्राः उपविष्टाः भवन्ति, तेषां मध्ये एकम् अत्र आगच्छ इति यदि अहं वदेयं तर्हि मम वाक्यं विधिवाक्यमेव, न तु नियमवाक्यम्। इतरेषां निवृत्तये अहं न उक्तवान्, यः न आगतः तं प्रेरयितुमेव अहम् उक्तवान्। तद्वत् आकार इकार औकाराणां वृद्धिः इति संज्ञा न प्राप्ता, अनेन सूत्रेण नूतनतया उच्यते इति कारणात् तादृशसंज्ञासूत्राणि वस्तुतः विधिसूत्राणि एव, नियमसूत्राणि इति न भवति। यतः तेषां सर्वेषां संज्ञिनां तादृशसंज्ञा अस्ति इति कोऽपि न जानाति। वृद्धिरादेच् इति सूत्रं पठित्वा एव जानीयात् एतेषां त्रयाणां वृद्धिः इति संज्ञा अस्ति इति। अतः नूतन अर्थबोधकः इति कारणात् विधिसूत्राणि न नियमसूत्राणि अपि तु संज्ञासूत्राणि न नियमसूत्राणि अपि तु विधिसूत्राणि एव। एवञ्च त्वया यत् उक्तं तत् असाधु। किमुक्तं? कृत्रिमाकृत्रिमन्यायस्य बीजं तावत् संज्ञासूत्राणां नियमत्व अङ्गीकारः एव इति यदुक्तं तत् असाधु। तेषाम् अगृहीतशक्तिग्राहकत्वेन, तेषाम् इत्युक्ते संज्ञासूत्राणि कथं सन्ति? अगृहीतशक्तिग्राहकाणि सन्ति। या शक्तिः न गृहीता न ज्ञाता, का शक्तिः? आकार ऐकार औकाराणां वृद्धिः इति शब्दस्य च मध्ये सम्बन्धः अस्ति इति शक्तिं तावत् शक्तिः तावत् न गृहीता न ज्ञाता। केन? छात्रेण। एवञ्च अगृहीतशक्तिं ज्ञापयति तत्सूत्रं ज्ञापकत्वेन विधित्वे सम्भवति। यत् अगृहीतशक्तिज्ञापकम् अगृहीतशक्तिग्राहकं तत् विधिः एव भवितुमर्हति। यदि विधित्वं तर्हि नियमत्वं न भवति। यतः सिद्धविषये असिद्धविषये एव विधिः, सिद्धविषये एव नियमः इति भेदः विद्यते। भवतु, एकः विषयः समाप्तः। पुनः सः वदति सर्वे सर्वार्थवाचकाः इति अभ्युपगमोऽपि योगिदृष्ट्या न तु अस्मदादिदृष्ट्या इति वदति। विशिष्य सर्वशब्दार्थज्ञानस्य अशक्यत्वात्। ननु व्याकरणशास्त्रे सर्वे सर्वार्थवाचकाः इति एकं वाक्यमस्ति, एकः नियमः अस्ति, न्यायः अस्ति। अयम् अभिप्रायः सर्वेषाम् अपि शब्दानां सर्वेपि अर्थाः वाच्यभूताः एव। सर्वे सर्वार्थवाचकाः। इदानीं लोकव्यवहारः कथम् अस्ति? घटः इत्युक्ते घटशब्दः कम्बुग्रीवादिमत् पदार्थस्य एव वाचकः, लोकप्रसिद्धः। गौः इति शब्दः तावत् सास्नालाङ्गूलादिमत् पदार्थस्य एव वाचकः, लोकप्रसिद्धः। परन्तु वैयाकरणाः किं वदन्ति? सर्वे सर्वार्थवाचकाः इत्युक्ते कम्बुग्रीवादिमत् पदार्थस्य गौः इति शब्दोपि वाचकः भवितुमर्हति। सास्नालाङ्गूलादिमत् पदार्थस्य घटः इति शब्दः अपि वाचकः भवितुमर्हति। सर्वे सर्वार्थवाचकाः। तर्हि अयं किं वदति? ननु संज्ञासूत्राणि नियमसूत्राणि एव सर्वे सर्वार्थवाचकाः इति न्यायदृष्ट्या आ ऐ औ अथवा वृद्धिः इति शब्दस्य आ ऐ औ इति एते अपि अर्थाः क ख ग घ ङ इति सर्वेपि वर्णाः अर्थाः, लोके विद्यमानाः सर्वेपि अर्थाः वृद्धिः इति शब्दस्य वाच्याः, सर्वे सर्वार्थवाचकाः। एवञ्च वृद्धिशब्दस्य सर्वार्थवाचकत्वं लोकतः न्यायतः सर्वे सर्वार्थवाचकाः इति न्यायतः सिद्धमेव। सिद्धे सति आरम्भः। यतः शिष्यः किं जानाति? वृद्धिशब्दस्य सर्वेपि वर्णाः सर्वेपि पदार्थाः वाच्याः, तेषां सर्वेषां मध्ये आकार ऐकार औकाराः अपि वाच्याः एव, तत् अहं जानामि। परन्तु आचार्यः वृद्धिरादेच् इति सूत्रं नूतनं यतः आरभते तेन ज्ञायते मम शास्त्रे वृद्धिशब्देन एते एव ग्राह्याः। एवं रीत्या यदि चिन्तयामः तर्हि वृद्धिरादेच् इति संज्ञासूत्रं नियमसूत्रं भवितुमर्हति।
सर्वे सर्वार्थवाचकाः इति दृष्ट्या सः वदति। सर्वे सर्वार्थवाचकाः इति अभ्युपगमः अपि सः न्यायः तावत् न तु अस्माकं विषये योगिविषये एव। किं कारणम् इत्युक्ते सर्वे इत्युक्ते सर्वे शब्दाः नाम लोके कियन्तः शब्दाः सन्ति इति सामान्यः मनुष्यः न जानाति। अन्ततो गत्वा अधिकं पठित्वा सहस्रम् अथवा कोटिशब्दान् एव सः अथवा लक्षशब्दान् एव ज्ञातुं पारयति। ततोप्यधिकशब्दाः सन्ति एकैकस्यामपि भाषायाम्। एकः सामान्यमनुष्यः तावत् सर्वं शब्दं न जानाति। तर्हि सर्वे एते शब्दाः इति कथं वा वक्तुं शक्नोति? सर्वार्थवाचकाः इत्युक्ते लोके विद्यमानान् सर्वानपि अर्थान् एकः सामान्यपुरुषः जानाति वा? न। अत्र किमस्ति पुरतः किमस्ति तदेव जानीयात्। भित्तेः परत्र किमस्ति इत्यपि कोऽपि न जानीयात्। परन्तु सर्व अर्थवाचकाः इत्युक्ते बहवः सर्वेपि अर्थाः। एवञ्च सर्वशब्दज्ञानमपि सामान्यस्य नास्ति, सर्व अर्थज्ञानमपि न सम्भवति। अतः सर्वेपि शब्दाः सर्वेषामपि अर्थानां वाचकाः इत्यपि न सम्भवति। अतः अयं न्यायः सर्वे सर्वार्थवाचकाः इति तावत् योगिदृष्ट्या एव, न तु अस्माकं दृष्ट्या। एवञ्च अस्माकं दृष्ट्या वृद्धिशब्दः न केवलम् आकार ऐकार औकाराणाम् इतरेषामपि सः वाचकः इति नैव वयं जानीमः। तं विषयं तावत् वृद्धिरादेच् इति सूत्रमेव ज्ञापयति इति कारणात् तत् सूत्रं विधिसूत्रमेव, न तु नियमसूत्रम्। योगिदृष्ट्या न तु अस्मदादिदृष्ट्या विशिष्य सर्वशब्दार्थज्ञानस्य अशक्यत्वात्। विशिष्य सर्वशब्दज्ञानम् अशक्यं, साधयितुम् अशक्यं। विशिष्य सर्व अर्थज्ञानमपि न सम्भवति मया उक्तम्। विशेषेण सामान्यतया वयं ज्ञातुं पारयामः लोके बहवः शब्दाः सन्ति, एतत् सामान्यज्ञानं। लोके बहवः अर्थाः सन्ति, सामान्यज्ञानं। विशेषेण लोके तत्र एतावन्तः शब्दाः सन्ति, एते शब्दाः सन्ति, एतावन्तः अर्थाः सन्ति, एते अर्थाः सन्ति इति विशेषेण ज्ञातुं न पारयामः। तादृशज्ञानं कस्य भवति? योगिनाम् एव भवति। अतः तेषां दृष्ट्या एव सर्वे सर्वार्थवाचकाः इति। सामान्यज्ञानं तु न बोधोपयोगी। तदनन्तरं वदति न वृद्धिरादेच् इति तावत् संज्ञासूत्रं नियमसूत्रमेव भवतु। सर्वे सर्वार्थवाचकाः इति अस्माकं दृष्ट्यापि भवति इति सः वदति। कथम् इत्युक्ते विशेषेण एतावन्तः एते शब्दाः सन्ति इति न जानामि, सामान्यतया बहवः शब्दाः सन्ति इति सामान्यतया अहम् इत्युक्ते सामान्यपुरुषः जानाति। विशेषेण एतावन्तः एते अर्थाः सन्ति इति न जानाति, परन्तु सामान्यतया बहवः अर्थाः सन्ति इति जानाति। एवञ्च सामान्यतया वृद्धिः इति शब्दः सामान्यतया सर्वेषामपि सर्व अर्थानां वाचकः इति सामान्यतया अहं जानामि। अतः तथा सिद्धे सति आदैच् इति करणात्, आदैच् वृद्धिरादैच् इति सूत्रकरणात् सिद्धे सत्यारम्भः नियमाय भवति इति वृद्धिशब्दस्य सर्व अर्थवाचकत्वे सिद्धे सति आदैच् वृद्धिः इति आरम्भात् नियमाय भवति इत्युक्तत्वात् वृद्धिशब्दः आकार ऐकार औकाराणाम् एव वाचकः इत्येवं दृष्ट्या नियमत्वं सम्भवति इति पृष्टे सः वदति। ननु प्रथमं तावत् नियमः कदा भवति इत्युक्ते ज्ञाने सत्येव। ज्ञानम् इत्युक्ते अस्य शब्दस्य एते अर्थाः इति यदा विशेषज्ञानं भवति तदानीं तेषां सर्वेषां मध्ये यदि एकः अर्थः निर्दिश्यते तदानीमेव सः अर्थः तावत् सः अर्थः एव विशेषार्थः। इतरे अर्थाः नियम्यन्ते, वार्यन्ते इत्येवं ज्ञातुं शक्नुमः। सामान्यतया अस्य शब्दस्य अनेके अर्थाः सन्ति इति यदि जानीमः तर्हि तत् ज्ञानं तावत् बोधोपयोगी न भवति इति अमुं विषयम् अन्यत्र अहम् उक्तवान्। एवञ्च
सर्वे सर्वार्थवाचकाः इति न्यायम् अवलम्ब्य सर्वेषां शब्दानां सर्वार्थवाचकत्वमपि अवलम्ब्य संज्ञासूत्राणां नियमसूत्रत्वम् अवलम्ब्य तदेव कृत्रिमाकृत्रिमन्यायबीजम् इति कथनं तावत् असाधु। एवञ्च कृत्रिमाकृत्रिमन्यायस्य संज्ञासूत्राणां नियमत्व अङ्गीकारः एव बीजम् इति कथनम् असाधु इति एतावत्पर्यन्तं येनां परिभाषां सः पूरयति। एतावता इयं परिभाषा समाप्ता। श्रीगुरुभ्यो नमः।